अष्टषष्टितमः श्लोकः। I'll read. Yeah. Om Archisman Kumbho Visuddhalma Vishodhanaha Aniruddho Praviravaraha Pratyupno Mira Vikramaha. Archisman, he by whose rays of light the sun, the moon and other bodies are endowed with rays of light. Chiraha, one who is worshipped by Brahma and other devas, who are themselves the objects of worship in all the worlds. Kumbha, he who contains in himself everything as in a pot. Visuddhatma, Visuddhatma, being above the three gunas, Sattva, Rajas and Tamas, the Lord is pure spirit and is also free from all impurities. Vishodhanaha, one who destroys all sins by mere remembrance. Aniruddha, the last one of the four Vyuhas, Vasudeva, Sankarsana, Pradyumna and Aniruddha, or one who cannot be obstructed by enemies. Apradirata, one who has no pradirada or an equal antagonist to confront. Pratyumna, one whose Dumna or wealth is of a superior and sacred order, or one of the four Vyuhas. Amita Vikramaha, one of unlimited prowess, or one whose prowess cannot be obstructed by anyone. Thank you. अर्चिष्मान् अष्टषष्टितमः श्लोकः। विष्णुसहस्रनामस्तोत्र। अर्चिष्मान् रचितः कुम्भः शुद्धात्मा विशोधनः अनिरुद्धः अप्रतिरथः प्रद्युम्नः अमितविक्रमः। अर्चिष्मान् इति प्रथमं नाम। अर्चिष्मन्तः अर्चिः इत्युक्ते अर्चि इत्युक्ते अग्निशिखा अथवा किरणः इति अर्थः। अर्चिष्मन्तः अर्चिष्मान् यस्य किरणाः सन्ति, अर्चिष्मान् इति किरणाः यस्य सन्ति, यस्य यः भाति, प्रतिभा अस्ति इति अर्चिष्मन्तः, अथवा स्वयमेव प्रतिभावान् भाति, अथवा अत्र भाष्ये किं दत्तमस्ति, अर्चिष्मन्तः यदि येन अर्चिषः चन्द्रसूर्यादयः स एव मुख्यः अर्चिष्मान् इति। अर्चिष्मन्तः इत्युक्ते ये कान्तियुक्ताः पदार्थाः विश्वे बहवः सन्ति, यथा चन्द्र, सूर्य, अग्नि इत्यादयः, तथा परन्तु ते सर्वे एव अर्चिष्मन्तः, परन्तु ते सर्वे अस्य प्रभावात् एव ज्वलन्ति, कान्तिं प्राप्नुवन्ति इति स एव मुख्यः अर्चिष्मान् इति अस्य नाम अर्चिष्मान् इति। अनन्तरं Is it Vishnu? Archismani Vishnu? विष्णु। विष्णुसहस्रनामे सर्वे विष्णु
सर्वाणि विष्णोः एव नामानि अर्चिष्मान् इति विष्णुपरं कथम् अर्थः दीयते विष्णुपरत अर्थः कथं भवति इति एव चिन्तनम् अत्र अर्चिष्मान् अर्चिष्मन्तः कान्तियुक्ताः पदार्थाः बहवः सन्ति तत् सर्वेषां कान्तियुक्तानां पदार्थानां कान्तिः अस्मादेव भवति अयमेव कान्तिं प्रददाति he only gives archi or that glow to all other glowing objects iti so he is the main archishman though there are many archishmantah but he is the main archishman then architah पूजितः इति अर्थः कथं पूजितः बहवः पुनः बहवः देवाः सन्ति देवताः सन्ति लोके ये अर्चिताः सन्ति they are also all worshipped but here he is called Archita. Why is called Archita? Because he is again worshipped by others who are worshipped by other people. Like he is the main worshipped one. मुख्य अर्चितः इति यथा सर्वलोकार्चितैः विरिञ्चादिभिः इत्युक्ते ब्रह्मादिभिः अपि अर्चितः सः ब्रह्मादिभिः अर्चितत्वात् अर्चितः सः अनन्तरं कुम्भः अत्र he who contains in himself everything like a pot. That's what this is given here. Kumbho tasmin sarvam pratishthitam iti kumbhaha iti ekam व्याख्यानमत्र शाङ्करभाष्यम् अस्ति अनन्तरं सत्यसन्धीयव्याख्यानमस्ति अत्र कुं भूमिं भासयति इति कुम्भः कु इत्युक्ते भूमिः कुं इत्युक्ते भूमिं भासयति कान्तिं ददाति इति भासयति भूमिम् इति कुम्भः इति अर्थः अस्ति अनन्तरं विशुद्धः विशुद्धः आत्मा यस्य सः विशुद्धात्मा इति सुलभम् अस्ति अत्र गुणत्रयातीततया विशुद्धः. Can we say सर्वव्यापी? कस्मिन् अर्थे कुम्भ इति सर्वव्यापी he is सर्वव्यापी. which word for which word is it architah kumbha vishuddhatma which one kumbha yeah kumbha one is given sarvayapi is there but here kumbha for the kumbha word meaning is given like a pot everything is contained in him in Narayana. So that is one meaning. Other meaning given is kum bhumim bhasayati. Kum means bhumi. He makes the bhumi to shine. So iti kumbha. Then vishuddhatma. Gunatrayatitataya vishuddhatma. So gunatraya guna santi. Tesha api अतीतः इति विशुद्धः विशुद्धात्मा गुणत्रयेण सह न बाधितः इति विशुद्धात्मा. स्मृतिमात्रेण अनन्तरम् अग्रिमं विशोधनः. स्मृतिमात्रेण पापानां क्षरणात् विशोधनः केवलं स्मरणमात्रेण पापहरणं भवति इति पापानां शोधनं करोति. शोधनम् इत्युक्ते शुद्धीकरोति इति विशोधनः. विशेषेण शोधयति इति विशोधनः. अनन्तरम् अनिरुद्धः
अनिरुद्धः निरुद्धः न भवति इति अनिरुद्धः, निरुद्धः बाधितः न भवति केनापि इति अनिरुद्धः इति एकः अर्थः। अथवा चतुर्व्यूहेषु चतुर्थः व्यूहः अनिरुद्धः। अस्य नारायणस्य मुख्यतया चत्वारि रूपाणि सन्ति। यथा वासुदेवः, संकर्षणः, प्रद्युम्नः, अनिरुद्धः इति। तेषु रूपेषु स्थित्वा सः सृष्टादि नियमन कार्यं करोति। वासुदेव, संकर्षण, प्रद्युम्न, अनिरुद्धः। तेषु रूपेषु एकं रूपम् इत्युक्ते अनिरुद्धरूपम् इति। अनिरुद्धरूपी नारायणः इति अनिरुद्धः। अनन्तरम् अप्रतिरथः। अप्रतिरथः प्रतिरथः इत्युक्ते वैरी, शत्रुः, यस्य रथः प्रति अथवा विरुद्धः अस्ति सः प्रतिरथः, शत्रुः। अयम् अप्रतिरथः, अस्य शत्रुः अथवा शत्रुत्वयोग्यः कोऽपि नास्ति इति अप्रतिरथः। सर्वश्रेष्ठः, one who has no pratiratha or even equal to confront इति अप्रतिरथः। प्रतिपक्षरहितः इति अप्रतिरथः। अनन्तरं प्रद्युम्नः। प्रद्युम्नः प्रकृष्टं द्युम्नम् अस्य इति प्रद्युम्नः। प्रद्युम्नम् इत्युक्ते द्रविणम् इति अर्थः दत्तः अस्ति। द्रविणम् इत्युक्ते पुनः सम्पत्, धनम् इति अर्थः भवति। प्रकृष्टं द्युम्नम् अस्य इति प्रद्युम्नः इति एकः अर्थः। अथवा पुनः वासुदेव, संकर्षण, प्रद्युम्न, अनिरुद्ध रूपेषु एकं रूपं प्रद्युम्नरूपम् अस्ति इति अपि अयं प्रद्युम्नः। अमितविक्रमः इति अन्तिमं नाम। अमितविक्रमः अमितः विक्रमः अस्य। अमितः अपरिमितः, अतुलितः विक्रमः अस्य इति अमितविक्रमः। अत्र अपरिमितविक्रमः इति सरलार्थः तु भवति। अन्यथा अत्र प्रद्युम्नो अमितविक्रमः इति पदमस्ति। प्रद्युम्नः अनन्तरं प्रद्युम्नोऽमितविक्रमः। अत्र अवग्रहः स्वीक्रियते चेत् अमितविक्रमः भवति। अवग्रहः न स्वीक्रियते चेत् केवलं मितविक्रमः भवति। प्रद्युम्नः मितविक्रमः। तदा कथम् अर्थः करणीयः इति। केवलं मितविक्रमः इति। अमितः इत्युक्ते अमितः, अपरिमितः। मित इत्युक्ते मेजर्। वेदप्रमाणप्रमितो विक्रमो यस्य। वेदादिप्रमाणप्रमितः विक्रमः यस्य विक्रमः अथवा तस्य शक्तिः, सामर्थ्यं मित इत्युक्ते प्रमाणितं। तस्य सामर्थ्यं प्रमाणितमस्ति वेदादिभिः। वेदेषु पुराणादिषु तस्य सामर्थ्यं प्रमितम् इत्युक्ते it has evidence, or it has been discussed, and it has been concluded there about his
samarthyam and shakti in the Vedadi. So it is mita. Mita vikrama ityapi kartum shakyate artha. Mita vikrama atva mita vikrama iti. Sir, Agastya Mune, this Kumbha, Agastya Munehe Namavi Kumbha Bhavaditu. Agastya Muni nama Kumbha Yoni. Kumbhodbhava. He was born in a pot. He is called Kumbha Sambhava or something. Kumbha Sambhava. Kumbha Sambhava, Kumbha Yoni, Kumbhodbhava. He was born in a pot. He himself is not a Kumbha. Kumbha is a pot, generally. So here Kumbha has given two meanings by two different Bhashakaras. One is the Kumbha who has everything, entire Vishwa inside him like a pot. That is one meaning. Another meaning given is just separating this Ku, Kum and Bha. Kum, Bha. Ku means Bhumi. Bha means one who gives, one who shines it. So it is Kumbha. Bhumim bhaseti. He shines the earth. So these two meanings are given by two different Bhashakaras. अस्तु विरमामः नमस्काराः पुनर्मिलामः धन्यवादः